संसार दावानलनिरलोका प्राणाय कारुण्य घनाघनत्यम् सकलन गुणार्णवश वन्दे गुरुश्रीचरणारविन्दम् महाप्रभु कीर्तन नित्य गीता बादित्रमाजन्मन सोरसेना रोमाञ्चकं पाशुतरङ्गभाजो वन्दे गुरुश्रीचरणारविन्दम् संसारदावानलनिरलोका प्राणाय कारुण्य घनाघनत्यम् सकलन गुणार्णवश वन्दे गुरुश्रीचरणारविन्दम् श्रीविग्रहाराधन नित्यनाना सिंगारतन्मन्दिरमार्जनादौ श्रीविग्रहाराधन नित्यनाना सिंगारतन्मन्दिरमार्जनादौ युक्तश्च भक्तांश्च निजुञ्जतोऽपि वन्दे गुरुश्रीचरणारविन्दम् युक्तश्च भक्तांश्च निजुञ्जतोऽपि वन्दे गुरुश्रीचरणारविन्दम् संसारदावानलनिरलोका प्राणाय कारुण्य घनाघनत्यम् प्राप्तश्चकल्याण गुणार्णवश वन्दे गुरुश्रीचरणारविन्दम् चतुर्विधासी भगवत्प्रसाद सर्वान्नचित्तान् हरिभक्तसङ्घान् चतुर्विधासी भगवत्प्रसाद सर्वान्नचित्तान् हरिभक्तसङ्घान् तृप्तैव तृप्तिं भजत सदैव तृप्तैव तृप्तिं भजत सदैव वन्दे गुरुश्रीचरणारविन्दम् वन्दे गुरुश्रीचरणारविन्दम् वन्दे गुरुश्रीचरणारविन्दम् श्रीराधिका माधवयरपार माधुर्यलीला गुणरूपनाम्नाम् श्रीराधिका माधवयरपार माधुर्यलीला गुणरूपनाम्नाम् प्रतीक्षण स्वादनलोकस्य प्रतीक्षण स्वादनलोकस्य वन्दे गुरुश्रीचरणारविन्दम् वन्दे गुरुश्रीचरणारविन्दम् वन्दे गुरुश्रीचरणारविन्दम् संसारदावानलनिरलोका प्राणाय कारुण्य घनाघनत्यम् प्राप्तश्चकल्याण गुणार्णवश वन्दे गुरुश्रीचरणारविन्दम् निकुञ्जजूनरतिकेली सिद्धै निकुञ्जजूनारतिकेली सिद्धै
जाजालिभिर्युक्तिरपेक्षणीया कुञ्जजोनारतिकलिसिद्धै जाजालिभिर्युक्तिरपेक्षणीया तत्रातिदाक्षादतिवल्लभस्य वन्दे गुरश्रीचरणरविन्दं वन्दे गुरश्रीचरणरविन्दं वन्दे गुरश्रीचरणरविन्दं वन्दे गुरश्रीचरणरविन्दं संसारदामानललिलोका प्राणायकान्न घनाघनतं भक्तकल्लनगुणान्नभस्य वन्दे गुरश्रीचरणरविन्दं वन्दे गुरश्रीचरणरविन्दं वन्दे गुरश्रीचरणरविन्दं साक्षाद्धरितेन समस्तशास्त्रैः युक्तस्तथा भावत एव सद्भिः साक्षाद्धरितेन समस्तशास्त्रैः युक्तस्तथा भावत एव सद्भिः किन्तु प्रभुः प्रिय एव तस्य वन्दे गुरश्रीचरणरविन्दम् प्रभो प्रिय एव तस्य वन्दे गुरश्रीचरणरविन्दम् संसारधामार्णललिलोका प्राणायकान्न घनाघनत्यं सकलनगुणार्णवस्य वन्दे गुरश्रीचरणरविन्दम् यस्य प्रसादात् भगवत्प्रसाद यस्य प्रसादात् न गति कुतोऽपि यस्य प्रसादात् भगवत्प्रसाद यस्य प्रसादात् न गति कुतोऽपि ध्यायं स्तुवं तस्य यशस्वी सन्धं ध्यायं स्तुवं तस्य यशस्वी सन्धं वन्दे गुरश्रीचरणरविन्दं वन्दे गुरश्रीचरणरविन्दं वन्दे गुरश्रीचरणरविन्दं वन्दे गुरश्रीचरणरविन्दं संसारदावानलनिलोका प्राणायकान्न घनाघनत्यं भक्तस्य कल्याण